वाल्मीकीय रामायणं बालकांडं अथ पंचविंशः सर्गः अथ तस्यामप्रेयस्य मुनिर्वचनमुत्तमं श्रुत्वा पुरुष शार्दूलः प्रत्युवाच शुभांगिरं अल्पवीर्या यदा यक्षि श्रूयते मुनिपुङ्गव कथं नागसहस्रस्य धारयत्यवलावलम् इत्युक्तं वचनं श्रुत्वा राघवस्यामितोजसः हर्षयन् श्लक्षणया वाचा सलक्ष्मणमरिन्दमं विश्वामित्रो ब्रवीद्वाक्यं शृणु येन वलोत्कटा वरदानकृतं वीर्यं धारयत्यवलावलं पूर्वमासीन्महायक्षः सुकेतुर्नाम वीर्यवान् अनापत्यः शुभाचारः स च तेपे महात्तपः पितामहस्तु सुप्रीतस्तस्य यक्षपतेस्तदा कन्यारत्नं ददौ राम ताटकां नाम नामतः ददौ नागसहस्रस्य बलं चास्यः पितामहः नात्वैव पुत्रं यक्षाय ददौ चासौ महायशः तां तु बालां विवर्धन्तीं रूपयौवनशालिनीं जम्भपुत्राय सुन्दाय ददौ भार्यां यशस्विनं कस्यचित्त्वथ कालस्य यक्षिपुत्रं व्यजायत मारीचं नाम दुर्धर्षं यः शापाद् राक्षसोऽभवत् सुन्दे तु निहते राम अगस्त्यमृषिसत्तमं ताटका सह पुत्रेण प्रधर्स्य येतुमिच्छति भक्षार्थं जातसंरम्भा गर्जन्ती साभ्यधावत आपतन्तीं तु तां दृष्ट्वा अगस्त्यो भगवान् ऋषिः राक्षसत्वं भजस्वेति मारीचं व्यजहारसः अगस्त्यः परमामर्शस्ताटकामपि सप्तवान् पुरुषादि महायक्षि विकृता विकृतानना इदं रूपं विहायाशु दारुणं रूपमस्तुते शेषासापकृतमर्षा ताटका क्रोधमूर्छिता देशमुत्स्मादयत्येन मगस्त्याचरितं शुभम् एणां राघव दुर्वृत्तां यक्षिं परमदारुणां गोब्राह्मण हितार्थाय जहि दुष्टपराक्रमां न झोनां सापसंसृष्टां कश्चिदुत्सहते पुमान् निहन्तुं त्रिषु लोकेषु त्वामृते रघुनन्दन नहि ते श्रीवधक्रीते घृणा कार्या नरोत्तम चातुर्वण्य हितार्थं हि कर्तव्यं राजसूनना नृशं सम नृशंसं वा प्रजारक्षणकारणात् पातकं वा सदोषं वा कर्तव्यं रक्षता सदा राज्यभारा नियुक्ताना मेष धर्मः सनातनः अधर्म्यां जहि काकुत्स्थ धर्मो हश्यां न विद्यते श्रूयते हि पुरा सक्रो विरोचनसुतां नृप पृथिवीं हन्तुमिच्छन्तीं मन्थरामभ्यशूदयत् विष्णुना च पुरा राम भृगप्रत्नीपतिव्रता अनिन्द्रं लोकमिच्छन्ति काव्यमाता निषूदिता एतेश्चान्येश्च बहुवि राजपुत्रैर्महात्मभिः अधर्मसहिता नार्योः हतः पुरुषसत्तमैः तस्मादेनां घृणां त्यक्त्वा जहि मच्छासनान् नृप इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे पञ्चविंशः सर्गः।